क्वाड सम्मेलनात् पूर्वं प्रधानमंत्री नरेंद्र मोदी वाशिंग्टन डीसी इत्यत्र जापान प्रधानमन्त्रिणा सह मेलनम् अनुष्ठितवान्। ऑस्ट्रेलिया देशस्य प्रधानमन्त्रिणा सह अपि जातं तदीयं मेलनम्। आर्थिक नागरिक सम्बन्धोन्नयनाय इह विशेषतः जाता चर्चा। प्रधानमंत्री मोदी वाशिंग्टन डीसी इत्यत्र संयुक्त राज्यामेरिकीयोपराष्ट्रपतिपदासीनां कमला हैरिस इत्येनां मिलितवान्। उभाभ्यां नेतृभ्यां जागतिक क्षेत्रीय विषय वैविध्यम् आदाय कृता गंभीरा चर्चा। प्रौद्योगिकी, स्वास्थ्य, शिक्षादि विषयाः अत्र प्रामुख्येन विमृष्टाः। प्रधानमंत्री अद्य क्वाड शिखर सम्मेलने भविष्यति सम्मिलितः। संयुक्त राज्यामेरिका भारत ऑस्ट्रेलिया जापान देशानां संघटनमस्ति क्वाड इत्यभिधेयम्। अत्र तावत् अन्ताराष्ट्रिय विषयेषु भविष्यति विशेष चर्चा इति आकल्यते। प्रधानमंत्री मोदी पञ्चशीर्षस्तरीयान् मुख्य कार्यकारी अधिकारिजनान् तत्र संयुक्त राज्यामेरिकायां मिलितवान्। 5G, नवीकरणीयोर्जा, ड्रोन विनिर्माण इत्येतेषां विषयाणाम् आधारं स्वीकृत्य तत्र विशेष चर्चा। रक्षा मंत्रालयेन तावत् तत्र 7,523 कोटि रूप्यकमूल्यान्विताः 118 संख्याकाः अर्जुनशतघ्नीः क्रेतुं प्रदत्ता स्वीकृतिः। आत्मनिर्भर भारताय महत्वपूर्णः अयं पदक्षेपः इति आकल्यते। अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे। साम्प्रतं विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी वाशिंग्टन डीसी इत्यत्र क्वाड शिखर सम्मेलनात् पूर्वं जापानस्य प्रधानमन्त्रिणं योशिहिदे सुगा इत्येतं सम्मिल्य द्विपक्षपरम् उपवेशनम् अनुष्ठितवान्। द्वाभ्यां नेतृभ्यां हिंद प्रशांत क्षेत्र संबद्धम् अर्थव्यवस्थातन्त्रं जनसंपर्कवर्धनं च उद्दिश्य गभीरा चर्चा विहिता। उभाभ्यां प्रधानमन्त्रिभ्यां वाणिज्य सांस्कृतिक सम्बन्धोन्नयनार्थम् अपि विशेषतः विमर्शः कृतः। प्रधानमंत्री नरेंद्र मोदी क्वाड शिखर सम्मेलनात् पृथक् ऑस्ट्रेलिया देशस्य प्रधानमन्त्रिणं स्कॉट मॉरिसन इत्येतं मिलितवान्। उभाभ्यां नेतृभ्यां कोरोना संक्रमणारम्भकालात् पश्चात् प्रथमं मेलनं कृतम्। वाशिंग्टन डीसी इत्यत्र जाते मेलने उभाभ्यां नेतृभ्यां द्विपक्षपराः क्षेत्रीयाः जागतिकमहत्वसंभृताः च विषयाः चर्चिताः। उभाभ्यां द्विपक्षीय व्यापकार्थिक सहयोग विषये जायमानां प्रगतिम् आलक्ष्य अपि सन्तोषः प्रकटितः। ऋतुचक्रम् अभिलक्ष्य सदैव अस्थैर्य स्थिति विषये अपि द्वाभ्यां देशाभ्यां सह एव अन्ताराष्ट्रियः समुदायः कथमिव किं च विशेषतः सम्पादयितुम् अर्हः इत्यपि अत्र उपवेशनक्रमे चर्चापथम् अभजत। एतदुपवेशनात् पश्चात् प्रधानमन्त्री ऑस्ट्रेलिया देशस्य प्रधानमन्त्रिणं भारतम् आगन्तुम् अपि निमन्त्रितवान्। एतदुपवेशनम् अभिलक्ष्य प्रधानमंत्री कार्यालयः ट्वीट माध्यमेन सन्दिष्टवान्। ऑस्ट्रेलिया देशेन सह मैत्री सम्बन्धक्रमम् अग्रे प्रवर्धयितुं प्रधानमंत्री स्कॉट मॉरिसन प्रधानमन्त्रिणा मोदिना सह संवादं स्थापितवान्। तेन उभयोः देशयोः मध्ये आर्थिक सम्बन्धम् उन्नेतुं जनैः सह जनान् च योजयितुम् एवमेव अन्ये सम्बद्धविषयाः चर्चिताः। अपरत्र ऑस्ट्रेलिया देशस्य प्रधानमंत्री स्कॉट मॉरिसन इत्येषः अपि एतदुपवेशनात् पश्चात् ट्वीट माध्यमेन सन्दिष्टवान् यत् संयुक्तराज्यामेरिका यात्राक्रमे मम ऑस्ट्रेलिया देशस्य च मित्रं भारतीय प्रधानमन्त्रिणं नरेंद्र मोदिनं सम्मिल्य अहं नितरां हर्षम् अनुभवामि। क्वाड सम्मेलनात् पूर्वं तेन सह वैयक्तिकी वार्ता जाता। वयं तावत् पारस्परिकीं सहभागितां सहयोगभावनां च इतोपि सबलां कर्तुम् अभिलषामः।
प्रधानमन्त्रिणः नरेन्द्रमोदिनः संयुक्तराज्यामेरिकीयोपराष्ट्रपतिपदासीनायाः कमला हैरिस् इत्येतस्याः च मध्ये द्विपक्षस्तरीयम् उपवेशनम् अद्य जातम्। प्रधानमन्त्रिणः मोदिनः स्वागतं कुर्वत्या कमला हैरिस् इत्येतया उक्तं यत् भारतं संयुक्तराज्यामेरिकादेशस्य महत्त्वपूर्णमित्रराष्ट्रमस्ति। कमला हैरिस् अत्र उक्तवती यत् जागतिकसहायतायै India, of course, is a very important partner to the United States. Throughout our history, our nations have worked together, have stood together to make our world a safer and stronger world. Mr. Prime Minister, when you and I last spoke in June, we talked about how our world is more interconnected and interdependent than ever before. And the challenges that we face today have highlighted that fact, be it COVID-19, the climate crisis, and the importance of our shared belief in a free and open Indo-Pacific region. कमला हैरिस् अत्र उक्तवती यत् जागतिकसहायतायै भारतं सदा एव प्रतिबद्धं भवति। अत्र कोरोना संक्रमणकालः एकं तथा विधमेव उदाहरणम्। On COVID-19, our nations have worked together. Early in the pandemic, India was a vital source of vaccines for other countries. When India experienced a surge of COVID in the country, the United States was very proud to support India in its need and response. Announcement that it will soon be able to resume vaccine exports. It is of particular note and admiration that India, I'm told, is currently vaccinating approximately 10 million people a day. तावत् प्रधानमन्त्रिणा कोरोना विरुद्धे युद्धे पारस्परिक सहयोग विषयमाश्रित्य संयुक्तराज्यामेरिकादेशः प्रशंसितः। अत्र द्विपक्षस्तरीये उपवेशने उभाभ्यां देशाभ्याम् इतोपि पारस्परिक सहयोग संवर्धनाय आशा प्रकटिता। यः संयुक्तराज्यामेरिकीयोपराष्ट्रपतिपदासीना कमला हैरिस् उक्तवती यत् हिन्द प्रशान्त क्षेत्रयोः पारस्परिकः सहयोगः प्रामुख्येन अभिवर्धनीयः। As it relates to the Indo-Pacific, the United States, like India, feels very strongly about the pride of being a member of the Indo-Pacific, but also the fragility and the importance and strength as well of those relationships, including maintaining a free and open Indo-Pacific. Finally, as democracies around the world are under threat, it is imperative that we defend democratic principles and institutions within our respective countries and around the world, and that we maintain what we must do to strengthen democracies at home. And it is incumbent on our nations to, of course, protect democracies in the best interest of the people of our countries. And Mr. Prime Minister, I look forward to discussing how our nations can continue to best work together to strengthen our relationship around our mutual concerns, around the challenges we face, but the opportunities that those challenges also present. I know from personal experience and from my family of the commitment of the Indian people to democracy and to freedom and to the work that may be done and can be done to imagine and then actually achieve our vision for democratic principles and institutions. तत्र प्रधानमन्त्री नरेन्द्रमोदी संयुक्तराज्यामेरिकादेशस्य उपराष्ट्रपतिपदासीनां कमला हैरिस् इत्येतां मिलितवान्। मेलनात् पूर्वं प्रदत्ते वक्तव्ये प्रधानमन्त्रिणा मोदिना कोरोना रोगस्य द्वितीयायां लहर्यां संयुक्तराज्यामेरिकाद्वारा भारताय प्रदत्तं साहाय्यं मुक्तकण्ठेन प्रशंसितम्। एक्सेलेंसी, सबसे पहले तो मेरा और मेरे डेलीगेशन का बहुत ही गर्मजोशी से स्वागत करने के लिए मैं आपका हृदय से बहुत बहुत आभारी हूँ। कुछ महीने पहले आपके साथ टेलीफोन पर विस्तार से बात करने का मुझे मौका मिला था और बहुत ही आत्मीयतापूर्ण और बहुत ही स्वाभाविक तरीके से आपसे जो संवाद करने का मुझे अवसर मिला वो मुझे हमेशा याद रहेगा और मैं इसके लिए बहुत आपका आभारी हूँ। और वो समय था जब भारत कोविड की दूसरी लहर से बहुत ही पीड़ित था, बड़ा संकट था। लेकिन उस समय जिस प्रकार से आत्मीयता से आपने भारत की चिंता की,
जो शब्द व्यक्त किए और जो सहायता के लिए हाथ बढ़ाया, इसके लिए मैं फिर एक बार हृदय से आपका आभार व्यक्त करता हूं। विश्व की अत्रैव प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् जगतः सर्वतः बृहतः प्राक्तनस्य च लोकतन्त्ररूपेण प्रसिद्धयोः भारतसंयुक्तराज्यामेरिकयोः मध्ये पारस्परिकी स्वाभाविकी सहभागिता अस्ति। तेन उक्तं यत् सामाजिकमूल्यादीनि अस्मदीयानि समानानि, एतदर्थं च पारस्परिकः अवबोधः सहयोगः अपि निरन्तरं वर्धमानः। प्रधानमंत्री नरेंद्र मोदी कमला हैरिस इत्येतस्याः संयुक्तराज्यामेरिकीये उपराष्ट्रपति निर्वाचने विजयम् अभिलक्ष्य तदीयः स विजयः ऐतिहासिकः इति निरूपितवान्। तेन उक्तं यत् सर्वे अपि भारतीयाः भवदीयं सम्माननं स्वागतं च कर्तुं तत्पराः। सः कमला हैरिस वर्यां भारतमागन्तुम् अपि निमन्त्रितवान्। प्रधानमंत्री उक्तवान् यत् भारतमपि यदा कोरोना संक्रमणविरुद्धं युद्धं कुर्वदासीत् तदा अत्रत्यं प्रशासनम्, अत्रत्याः समवायाः, भारतीयप्रवासिजनाः अपि सम्मिल्य अस्मभ्यं बलं प्रदत्तवन्तः। सः उक्तवान् यत् भारतीयसमुदायसम्बद्धा शक्तिः किं वा जनैः साकं जनानां दृढा एकता तु अस्माकं परिचयः। संयुक्तराज्यामेरिकायाः शीर्षसमवायानां मुख्यकार्यकारी अधिकारिभिः साकं मेलनसमये प्रधानमंत्री नरेंद्र मोदी ट्वीट माध्यमेन लिखितवान् यत् भारते निवेशम् अभिलक्ष्य शीर्षस्तरीयसमवायानां मुख्यकार्यकारी अधिकारिभिः, वाणिज्यक्षेत्रीयैः अन्यैः नेतृभिः च साकं व्यापकरूपेण चर्चा अभवत्। ते सर्वे भारतस्य आर्थिकपरिदृश्ये जायमानस्य परिष्कारमार्गस्य प्रशंसां कृतवन्तः। भारतसंयुक्तराज्यामेरिकयोः मध्ये घनिष्ठैः आर्थिकसम्बन्धैः अस्माकं राष्ट्राणां जनानां कृते लाभः उपपादितः भवति। उत्तरप्रदेश संस्कृत संस्थानस्य अध्यक्षपदाय डॉक्टर वाचस्पति मिश्रः पुनरपि नामक्रमपूर्वकं पञ्चमवारम् उत्तरप्रदेशप्रशासनस्थेन भाषानुभागेन चितः अभवत्। अवधेयास्पदं तथ्यम् एतत् यत् तदीयः अध्यक्षपदपरः वर्तमानः कार्यकालः एतस्य वर्षस्य सेप्टेम्बर् मासिके 24तमे दिनाङ्के अर्थात् अद्य एव समाप्तिं प्रति जायमानः आसीत्। तावत् पुनरपि संस्कृतप्रसाराय तत्परः डॉक्टर वाचस्पति मिश्रः उत्तरप्रदेश संस्कृतसंस्थानस्य अध्यक्षपदे आसीनः सन् संस्कृतं जनभाषारूपेण सर्वत्र प्रस्तोतुं संस्कृतभाषणदक्षता प्रवर्धिनीं 20-होरात्मिकीं योजनाम् अथ ईदृशीः एव अन्याः विविधाः विशिष्टाः च योजनाः प्रारब्धुं सवेगम् अन्वितः भूयात् इति आशास्यते, आकल्यते अपि। एतस्मिन्नेव योजनान्वयनक्रमे एतत् तथ्यम् अतीव महत्त्वपूर्णं यत् संस्कृतश्री संवर्धनं प्राशासनिकसेवादिभिः अपि अधिकाधिकं सम्बद्धं भवेत्। एतदर्थं डॉक्टर मिश्रस्य आरभ्यमाणः अभिनवः अयं कार्यकालः संस्कृतानुरागिजनैः वीक्ष्यते, प्रतीक्ष्यते अपि। रक्षामन्त्रालयेन 7,523,000,000,000 118 संख्याकाः अर्जुनशतघ्नीः क्रेतुं प्रदत्ता स्वीकृतिः। आत्मनिर्भरभारताय अयं महत्त्वपूर्णः पदक्षेपः इति ध्यातव्यम्। एतत् वार्ता संस्करणं सम्पद्यते अधुना। अभिनववार्ताः पुनरादाय समुपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।